अस्य श्रीकेतुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप्-छन्दः केतुर्देवता श्रीकेतुग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोस्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीडयन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुप्तधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुञ्च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनम्। केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। इति श्रीकेतुस्तोत्रं सम्पूर्णम्।